गम्भीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहं। गम्भीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहं। गम्भीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहं। गम्भीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहं। गम्भीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहं। गम्भीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहं। गम्भीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहं। गम्भीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहं। गम्भीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहं। गम्भीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहं। गम्भीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहं। गम्भीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहं। गम्भीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहं। गम्भीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहं। गम्भीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहं। गम्भीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहं। गम्भीरं महाविष्णुं यलन्तं सर्वतोमुखं
निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम्
गम्भीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहं गम्भीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहं गम्भीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहं गम्भीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहं गम्भीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहं गम्भीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहं गम्भीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहं गम्भीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहं गम्भीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहं गम्भीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहं गम्भीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहं गम्भीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहं गम्भीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहं गम्भीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहं गम्भीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहं गम्भीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहं गम्भीरं महाविष्णुं यलन्तं सर्वतोमुखं
निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम्
उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखं
निसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् निसिंहं भीषणं भद्रं
मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम् उग्रं वीरं महाविष्णुं यलन्तं सर्वतोमुखं निसिंहं भीषणं भद्रं मृत्युं नमाम्यहम्।